शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परसतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे सुखतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः सान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतां सुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्। स्रष्टेति शक्तिः। उद्भवक्षोभणो देव इति परमो मन्त्रः। शङ्खभृन्नन्दकी चक्रीति कीलकम्। साङ्गधन्वा गदाधर इत्यस्त्रम्। रथाङ्गपाणिरक्षोभ्य इति नेत्रम्। त्रिसामासामगस्सामेति कवचम्। आनन्दं परब्रह्मेति योनिः। ऋतुः सुदर्शनः काल इति दिग्बन्धः। श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः। ध्यानम्। क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैः उपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्देनः पुनीयात् अरिनलिनगदाशङ्खपाणिर्मुकुन्दः। पादौ यस्य नाभिर्वियदसुरनिलः चन्द्रसूर्यौ च नेत्रे करुणावासास्तिरोद्यौः मुखमपि दहनो यस्य वास्तेयमब्धिः। अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। कान्ताकारं भुजगशयनं पद्मनाभं सुरेशं स्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतं राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। हरिः ॐ। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वशिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थैरो ध्रुवः। अग्राह्या शाश्वतकृष्णो लोहिताक्षा प्रदर्दनः। प्रभूतस्त्रिककुब्धामा पवित्रं मङ्गलं परम्। ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः। अनुत्तमो दुरादर्शा कृतघ्ना कृतिरात्मवान्। सुरेशा शरणं शर्मा विश्वरेता प्रजाभवः। अहः संवत्सरो व्याळ प्रत्यया सर्वदर्शनः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः। ऋषाकपीरमेयात्मा सर्वयोगा विनिस्मृतः। वसुर्वसुमना सत्या समात्मा सम्मितः समः। अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रो विश्वयोनि शुचिस्रवः। अमृता शाश्वतस्तानुः वरारोहो महातपाः। सर्वघा सर्वविद्भानो विश्वक्सेनो जनार्दनः। वेदो वेदविदव्याङ्घो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षा कृताकृतः। चतुरात्मा चतुर्व्यूहा चतुर्द्रष्टा चतुर्भुजः। ब्राजिष्णुर्भोजनं भोक्ता सहिष्णु जगदादिजः। अनघो विजयो जेता विश्वयोनि पुनर्वसुः। उपेन्द्रो वामनप्रांशु अमोघा सुचिरूर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्य सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देशा वपुः श्रीमान् अमेयात्मा महाद्रिधृत्। महेश्वासो महीभर्ता श्रीनिवासा सताङ्गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः। मरीचिर्दमनो हंसा सुवर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभा प्रजापतिः। अमृत्यु सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः। अजो दुर्दर्शनः शास्ता विस्तृतात्मा सुरारिः। गुरुर्गुरुतमो दामा सत्यसत्या पराक्रमः। निमिषो निमिषस्रग्भी वाचस्पतिरुदारदिः। अग्रणीर्ग्रामणि श्रीमान् न्यायो नेता समीरनः। सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपात्। आवर्तनो निवृत्तात्मा संवृता सम्प्रमर्दनः। अहः संवर्तको वह्नि अनिलो धरणीधरः। सुप्रसादा प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टा शिष्टकृच्युचि। सिद्धार्था सिद्धिसङ्कल्पा सिद्धिदा सिद्धिसाधनः। वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपा शिपिविष्टप्रकाशनः। ओजस्तेजोद्युतिधरा प्रकाशात्मा प्रतापनः। बुद्धस्पष्टाक्षरो मन्त्रचन्द्रांशुर्भास्कराद्युतिः। अमृतांशुद्भवो भानु शशिबिन्दुः सुरेश्वरः। औषधं जगतः सेतु सत्यधर्मा पराक्रमः। भूतभव्यभवन्ना पवन पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदप्रभुः। युगादिकृद्युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्राजीदनन्तजीत्। इष्टो विशिष्टशिष्टेष्टा शिखण्डी न हृशो हृशः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतप्रथितप्राणप्राणदो वासवानुजः। अपारं निधिरधिष्ठानम् अप्रमत्ता प्रतिष्ठितः। स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानु आदिदेवा पुरन्दरः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः। अनुकूला शतावर्ता पद्मी पद्मनिवेक्षणः। पद्मनाभोरविन्दाक्ष पद्मगर्भा शरीरभृत्। महर्ति बुद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शरभो भीमा समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाबाघो वेगवानमिताशनः। उद्भवक्षोभनो देवा श्रीगर्भा परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहा। व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः। परर्धी परमस्पष्ट तुष्टः पुष्टः सुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठपुरुष प्राण प्राणद प्रणव पृथु। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः। ऋतुः सुदर्शनः काला परमेष्टि परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्तावरस्तानो प्रमाणं बीजमव्ययम्। आर्तो नार्तो महाकोशो महाभोगो महादनः। अनिर्विन्नस्तविष्टो भूधर्मायूपो महामकः। नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः। यज्ञ इज्यो महेज्यश्च क्रतुसत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरबाहुर्विदारणः। स्वापना स्ववशो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुद्धर्मकृद्धर्मी सदसत्क्षरमक्षरम्। अविज्ञाता सहस्रांशु विधाता कृतलक्षणः। गभस्ति नेमि सत्त्वस्ता सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपोमृततपः सोमा पुरुजित्पुरुषत्तमः। विनयोजय सत्यसन्धो दाशार्ह शाश्वतां पतिः। जीवो विनयितः साक्षी मुकुन्दो मितविक्रमः। अम्भो निधिरनन्तात्मा महोदतिशयोऽन्तकः। अजो महर्षा स्वाभाव्यो जितामित्रप्रमोदनः। आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्या कृतघ्नो मेदिनीपतिः। त्रिपदस्त्रिदशाध्यक्षा महाशृङ्गाकृतान्तकृत्। महावराहो गोविन्द सुषेणा कनकाङ्गदीं। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेदास्वाङ्गो जितकृष्णो दृढः सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षा पुष्कराक्षो महामनाः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्या सहिष्णुर्गतिसत्तमः। सुधन्वा कण्डपरशुद्धारुणो द्रविणप्रदः। दिवि स्पृक् सर्वदृग्व्यासो वाचस्पतिरयोनिजः। त्रिसामः सामगः सामा निर्वाणं भेषजं विषक्। सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम्। शुभाङ्गः शान्तिदस्रष्टा कुमुदा कुवलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्चिवः। श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमताम्बरः। श्रीदश्रीशा श्रीनिवासा श्रीनिधि श्रीविभावनः। श्रीधर श्रीकर श्रेया श्रीमान् लोकत्रयाश्रयः। स्वक्षस्वङ्गाशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः। उदीर्णः सर्वतच्चक्षुरनीशा शाश्वतस्थिरः। भूषयो भूषणो भूति विशोकः शोकनाशनः। अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः। कालनेमिनिहा वीरा शौरी शूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशा केशवा केशिहा हरिः। कामदेवा कामपाला कामी कान्तकृतागमः। अनिर्देश्या वपु विष्णु वीरो नन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मा विवर्धनः। ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्माग्नो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तव्यस्तव प्रियस्तोत्रं स्तुतस्तोतारणप्रियः। पूर्णपूरयिता पुण्या पुण्यकीर्तिरनामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहविः। सद्गति सत्कृति सत्ता सद्भूति सत्परायणः। शूरसेनो यदुश्रेष्ठा सन्निवासा सुयामुनः। भूतवासो वासुदेवा सर्वासु निलयो नलः। दर्पः दर्पदो दृप्तो दुर्धरो तापराजितः। विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्ता शतमूर्ति शताननः। एको नैकोस्तव किं यत्तत्पदमनुत्तमं। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी। वीरः विषमशून्यो घृताशीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत्। सुमेधा मेधजो धन्य सत्यमेधाधराधरः। तेजो हृषो द्युतिधरा सर्वशस्त्रावृताम्बरः। प्रग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्ति चतुर्बाहु चतुर्व्यूहा चतुर्गतिः। चतुरात्मा चतुर्भावा चतुर्वेदा विदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहां। शुभाङ्गो लोकसारङ्गः सुतन्तु तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। आर्को वाजः सनशृङ्गी जयन्तः सर्वविजयीं। सुवर्णबिन्दुरक्षोभ्या सर्ववागीश्वरेश्वरः। महाह्रदो महागर्तो महाभूतो महानिधिः। कुमुद कुन्दर कुन्द पर्जन्या पावनो निलः। अमृतांशो मृतवपु सर्वज्ञ सर्वतोमुखः। सुलभ सुव्रता सिद्धा शत्रुजी शत्रुतापनः। नघ्रोथो दुम्बरो श्वास्ता शानूरान्ध्रनिषूदनः। सहस्रार्ची सप्तजिह्वा सप्तैरा सप्तवाहनः। अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः। अनुबृहकृशस्थूलो गुणाभृन्निर्गुणो महान्। अधृता स्वधृता स्वास्थ्या प्राङ्वंशो वंशवर्धनः। भारभृत्कथितो योगी योगीशः सर्वकामदः। आश्रमश्रमणक्षामा सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजिता सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विका सत्या सत्यधर्मा परायणः। अभिप्राया प्रियार्योर्हा प्रिया कृत्प्रीतिवर्धनः। विहाय स गतिर्ज्योति सुरुचिर्हुत भुग्विभुः। रविर्विलोचनः सूर्या सविता रविलोचनः। अनन्तो हुत बुद्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विन्नः सदामर्षि लोकाधिष्ठानमद्भुतः। सनत्सनतनातामा कपिला कपिरव्ययः। स्वस्तिदा स्वस्ति कृस्वस्ति स्वस्ति भुग् स्वस्ति दक्षिणः। अरौद्रकुण्डली चक्री विक्रम्यूर्जितशासनः। शब्दादिगा शब्दसः शिशिरा शर्वरीकरः। अक्रूरापेशलो दक्षो दक्षिणाक्षमिणाम्बरः। विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनपर्यवस्थितः। अनन्तरूपोऽनन्तश्रीजितमन्युर्भयापः। चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनाधि भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः। जननो जनजन्माधि भीमो भीमपराक्रमः। आधारा निलयो दाता पुष्पः सा प्रजागरः। उद्भगा सत्पताचारा प्राणद प्रणवपनाः। प्रमाणं प्राणनिलया प्राणदृत् प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः। भूर्भुवः स्वस्तरुस्तारा सविता प्रपितामहः। यज्ञो यज्ञापतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभृग् यज्ञसाधनः। यज्ञान्तकृत् यज्ञगुह्यामन्नामन्नार एव च। आत्मयोनि स्वयं जातो वैखानः सामगायनः। देवकीनन्दनस्रष्टा क्षितीशा पापनाशनः। शङ्खभृत् नन्दकी चक्री शार्गधन्वा गदाधरः। नृताङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। श्रीसर्वप्रहरणायुध ॐ नम इति। वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी। श्रीमन्नारायणो विष्णु वासुदेवो विरक्षतु। वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी। श्रीमन्नारायणो विष्णु वासुदेवो विरक्षतु। श्री वासुदेवो विरक्षतु ॐ नम इति। इतीदं कीर्तनीयस्य केशवस्य महात्मनः। नाम्नां सहस्रं दिव्यानाम् अशेषणा प्रकीर्तितं। यैदं शृणुयात् नित्यं यच्छापि परिकीर्तयेत्। नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानव। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धा स्यात् शूद्रा सुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्मम् अर्धार्थी चार्थमाप्नुयात्। कामानावाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम्। भक्तिमन्या सतोत्ताय शुचि सद्गतमानसः। सहस्रं वासुदेवस्य नाम्नां मेतत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च। अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। भवत्यारोगो द्युतिमान् बलरूपा गुणान्वितः। रोगार्तो मुच्येत् रोगात् बन्धो मुच्येत बन्धनात्। भयान् मुच्येत भीतस्तु मुच्येदापन्न आपदः। दुर्घन्यातिथिरत्याशु पुरुषोत्तमं। स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मार्त्यो वासुदेवपरायणः। सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित्। जन्म मृत्युजरा व्याधि भयं नैवोपजायते। इमं स्तवामधीयाना श्रद्धा भक्तिसमन्वितः। युज्येदात्मा सुखक्षान्ति श्रीधृति स्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः। भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। द्यौसचन्द्रार्कनक्षत्रं खं दिशो भूर्महोदधिः। वासुदेवस्य वीर्येण विद्रुतानि महात्मनः। ससुरासुरगन्धर्वं सयक्षो रगराक्षसं। जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारा प्रथमं परिकल्पते आचारा प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषया पितरो देवा महाभूतानि धावतः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदा शास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महाद्भूतं पृथग्भूतान्यनेकशाम् त्रीन् लोकान् व्याप्यौ भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छते पुरुष श्रेयः प्राप्तुं सुखानि च विश्वेश्वरामजं देवं जगता प्रभुमव्ययं भवन्ति ते पुष्कराक्षं न ते यान्ति पराभवम् ॐ न ते यान्ति पराभवम् ॐ नम इति। अर्जुन उवाच पद्मपत्रविशालाक्षा पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्राता भव जनार्दना। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छाति पाण्डवां सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नम इति। श्रीव्यास उवाच वासनात् वासुदेवस्य वासितं ते भुवनत्रयं सर्वभूतानिवासोऽपि वासुदेवा नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु तव ॐ नम इति। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम्ना सहस्रकं पठ्यते पण्डितैर्नित्यं स्तोतुमिच्छाम्यहं प्रभो। श्री ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन ॐ नम इति। श्री ब्रह्म उवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। श्री सहस्रकोटियुगधारिण ॐ नम इति। श्री सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोर्भूति ध्रुवाणी तिर्मतिर्ममः। श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विषन्ना शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रं विमुक्त दुःखा सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। नारायणायेति समर्पयामि।